नमस्कार मित्राणि शुभसन्ध्या। संस्कृतभाषामनोविज्ञानं पुनश्च संस्कृतशिक्षादानं पद्धतिं समादृत्य प्राक्टिस् सेट् 3 एव कियत् वर्षात् पूर्वम् आसीत्, किन्तु काचित् समस्या कारणात् तस्य यत् उत्तरकुञ्चिका आसीत् अथवा यत् वीडियो आसीत् तद् विलुप्तः जातः। इदानीं तद् वीडियो अस्माकं चैनल् मध्ये न उपलभ्यते। तदर्थमेव वयं सम्प्रति एकं नूतनं वीडियों निर्माणं कृतवन्तः। तद्दिवसे केऽपि तत्र दृष्टवन्तः, तत्रापि काश्चन त्रुटयः अपि आसन्। यथा एकस्य प्रश्नस्य उत्तरमपि अहं भ्रमवशात् तत्र अशुद्धमपि उक्तवान्, किन्तु तस्यापि समाधानमपि अत्रापि अभवत् एव। अतः एतद् नूतनम् अस्ति। पुनरेकवारं भवन्तः एतत् पश्यन्तु। सम्पूर्णं सत्रि यत्र कुत्रापि संशयः भवति अनन्तरं पृच्छन्तु एव। तर्हि प्रारम्भं कुर्मः एव। यदि इदानीं पर्यन्तं सब्स्क्रैब् न कृतवन्तः सब्स्क्रैब् कुर्वन्तु, येन कक्षायाः सूचनाः प्राप्स्यन्ते, पुनश्च मॉक टेस्ट अथवा प्राक्टिस् सेट् निमित्तं यः सूचनाः अपि आगच्छति तत्सर्वमपि भवन्तः प्राप्स्यन्ति। टेलिग्राम् मध्ये अपि प्रविशन्तु, तथा भवन्तः PDF आदयः प्राप्स्यन्ति एव। विगतदिने गद्यशिक्षणसम्पर्के एकं वीडियो अहं निर्मितवान् आसम्। तत्रापि गद्यं द्विविधम् इति उक्तवान् आसं, दृश्यश्रव्य इति। किन्तु तत्र सम्यक् भवति, काव्यं द्विविधं भवति, एकं भवति दृश्यम्, अन्यमेकम् अस्ति श्रव्यं। गद्यमपि द्विविधमेव भवति, एकः अस्ति विशेषकः, अन्य एकः अस्ति पर्यायबन्धः इति। एवं प्रकारेण गद्यमपि द्विविधं भवति। श्रव्यं त्रिविधं भवति, गद्य पद्य चम्पू एवं प्रकारेण। तत्रापि पर्यायबन्धः अपि पञ्चेषु भागेषु विभक्तः भवति। एकः भवति परिकथा, खण्डकथा, सरलाकथा, कथा, आख्यायिका। एवं प्रकारेण गद्यस्य विभाजनं भवति। एतस्य स्क्रीन्शाट् अपि भवन्तः स्वीकर्तुम् अर्हति। इतोपि अहम् एतस्य विषये वाट्साप् समूहे पुनश्च टेलिग्राम् मध्ये अपि प्रेषयिष्यामि। पंचतंत्रग्रन्थः यदस्ति तत्र पंचतन्त्राः सन्ति। प्राथमिकसमये मित्रभेद, मित्रप्राप्ति, काकलुकीय, अपरिपक्षित, काकर, कारकः, लब्धप्रयाण एवं प्रकारेण पञ्चभागाः अपि तत्र सन्निहिताः सन्ति एव। इदानीं प्रश्नानाम् अभ्यासं कुर्मः, प्रारम्भं कुर्मः। प्रारम्भिकसमये द्वितीयप्रश्नः एव अस्ति। संस्कृत अध्यापनाय भण्डारकर मतानुसारं का उपकारिका पद्धतिः अभवत्? प्रश्नम् एवम् अस्ति। भण्डारकर मतानुसारं सर्वाधिक उपकारिका पद्धति छात्राणां कृते यत् आवश्यकं पद्धति भवति तस्य पद्धत्याः नाम किमस्ति? मित्राणि, अत्र समुचितम् उत्तरं भवति व्याकरण अनुवाद पद्धति। यतोहि श्रीगोपालकृष्ण भण्डारकर महोदयः 1856 तमवर्षे एव एतस्य पद्धतेः आरम्भं करोति भारतवर्षे। क्षम्यतां, तदा आरम्भः भवति। भण्डारकर श्रीगोपालकृष्ण भण्डारकर महोदय तस्याः पद्धत्याः भारतवर्षे आरम्भं करोति। अतः तस्य नामानुगुणमेव एतद् भण्डारकर पद्धतिः इति भवति। पद्धत्याः नियमः एवं भवति यत् सामान्यभाषाम् अथवा अन्यभाषां नाम मातृभाषां प्रति अनुवादं कृत्वा पाठनीयम् इति। एषा विधिः अपि 4 भागेषु विभक्ता भवति। अस्तु, अग्रे पश्यामः। सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः। यदि भवन्तः प्राक्टिस् सेट् इदानीं पर्यन्तं न दत्तवन्तः तर्हि डिस्क्रिप्शन् मध्ये लिङ्क् अस्ति, तत्र गत्वा भवन्तः भागं ग्रहीतुम् अर्हन्ति। विद्यालय भाषा शिक्षा नीति ज्ञायते इत्युक्ते लैंग्वेज इन स्कूल एजुकेशन पॉलिसी। विद्यालयस्तरे यः शिक्षा प्रणाली अस्ति सा शिक्षा प्रणाली कीदृशी शिक्षा प्रणाली अस्ति? बहुभाषीय शिक्षा इति, शिक्षायां भाषा इति, मातृभाषा आधारित बहुभाषावाद इति, त्रिभाषासूत्रम् इति। अत्र मित्राणि समीचीनम् उत्तरं यदि पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति त्रिभाषासूत्रम् इति। अस्माकं विद्यालयस्तरे त्रिभाषासूत्रमेव प्रचलति। प्रथमभाषा मातृभाषा भवेत्, द्वितीयभाषा तत्र किमपि आङ्ग्लभाषा अथवा यदि हिन्दी राज्यम् अस्ति तर्हि तत्र या कापि भारतीयभाषा भवेत्। यदि हिन्दी राज्यम् अस्ति चेत् तत्र हिन्दीतर अन्य कापि भाषा अथवा अन्य भारतीयभाषा भवेत्। एवं प्रकारेण भारते विद्यालयस्तरे इत्युक्ते प्रथमी कक्षातः अष्टमी कक्षापर्यन्तं त्रिभाषासूत्रं प्रचलति। केषुचित् प्रान्तेषु नवमी दशमी मध्ये अपि त्रिभाषासूत्रं परिचालयन्ति। अतः विद्यालयस्तरीयभाषाशिक्षानीति इत्युक्ते त्रिभाषासूत्रम् इति वक्तुं पारयामः एव। परवर्ती प्रश्नः अस्ति। कस्यां पद्धत्यां शिक्षणं सर्वं मौखिकम् आसीत्? इत्युक्ते अधोलिखिते यः पद्धतयः सन्ति तेषु कस्यां पद्धत्यां सर्वाः विधयः एव सर्वाणि कार्याणि अस्माकं मौखिकपद्धत्यामेव प्रचलितः आसीत् एव। परम्परागतपद्धति, भण्डारकरपद्धति, पाठ्यपुस्तकपद्धति, निर्वाधपद्धति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं भवति परम्परागतपद्धति। अस्माकं या परम्परागतपद्धतिः आसीत् परम्परागतपद्धत्यां सर्वे सम्पूर्णशिक्षाप्रणाली एव अस्माकं किम् आसीत् नाम परंपरा इत्युक्ते मौखिकरूपेण एव आसीत्, तत्र किमपि लिखितरूपेण न आसीत् एव।
शिक्षकः तत्र आदर्शवाचनं करोति, छात्र अनुवाचनं करोति, एवं प्रकारेण मौखिक अभ्यास अत्र कण्ठस्थीकरणस्य उपरि अधिकं ध्यानमेव आसीत्। अतः अस्माकं पूर्वम् इत्युक्ते प्राचीनशिक्षाप्रणाली, पारम्परिकगतशिक्षाप्रणाली नाम मौखिकम् एव अधिकाधिकः आसीत्। परवर्ती प्रश्नं पश्यन्तु। पञ्चमप्रश्नः अस्ति समुच्चय भाषा उपागमः अस्ति। समुच्चय भाषा उपागमः प्रश्नमेव किञ्चित् सम्यक् रूपेण अवगच्छन्ति चेत् वरं भवति। समुच्चय इत्युक्ते सम्यक् भाषा उपागमः, उपागमः इत्युक्ते शिक्षणं, सम्यक् रूपेण भाषा शिक्षणं कथं भवति, आङ्ग्लभाषा होल् लाङ्ग्वेज् अप्रोच् कथम् अस्ति, कः नियमः अस्ति। चत्वारि विकल्पाः सन्ति एव। विद्यार्थीनां भाषा अधिगमः भवति अक्षरध्वनिज्ञानात् अनन्तरं शब्दानां शब्दसमूहानां वाक्यानां च ज्ञानेन इति अवधारणा। विद्यार्थीनां भाषा अधिगमः भाषिकखण्डेभ्यः अनन्तरं ते वर्णानाम् अक्षराणां च बोधं कुर्वन्ति इति अवधारणा। भाषा अधिगमस्य आरम्भः भवति लघुतमेन एककेन वर्णमालायाः इति अक्षरेण इति अवधारणा। सर्वा भाषा समानमार्गेण एव अधिगम्यन्ते इति अवधारणा। एतेषु सम्यक् उत्तरं किं भवन्ति भवन्तः अपि वक्तुम् अर्हन्ति एव। किम् अत्र सम्यक् उत्तरं भवति, पूर्वमपि चर्चां कृतवान्, अतः ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् विकल्पः भवति द्वितीयविकल्पः एव। किञ्चित् स्पष्टतां करोमि, प्रश्नस्य विकल्पं कथं द्वितीयविकल्पः एव समीचीनः भवति तस्मिन् विषये किञ्चित् स्पष्टतां करोमि। पश्यन्तु एकवारं, वयं यदा लघु शिशवः आसन्, प्रारम्भिकसमये अस्माकं कस्य ज्ञानम् अभवत्, प्रारम्भिकसमये वयम् एतत् दृष्टवन्तः, भाषिकखण्डः। भाषिकखण्डः इत्युक्ते प्रारम्भिकसमये अस्माकम् आरम्भशिक्षा भाषाद्वारा एव भवति। भाषिकखण्डः इत्युक्ते अ इति वर्णस्य ज्ञानं। प्रारम्भिकसमये एवं कश्चन पाठितवान्, एतत् करोतु, परवर्ती समये एतत् करोतु। एतत् अक्षरज्ञानं विषये अहं वदामि। भाषिकखण्डः इत्युक्ते प्रारम्भिकसमये माता वदति, स्वस्य नाम वक्तुं वदति, मा इति वदतु। प्रारम्भिकसमये शिशु मा इति वक्तुमपि न पारयति, अथवा मातास्थाने मा अथवा अमा इति किमपि वदति, लघु लघु शब्दखण्डमेव वदति। अनन्तरमेव सः सम्पूर्णज्ञानं प्राप्नोति। एतदेव भवति अस्माकं भाषिकखण्डेतः सम्पूर्णभाषाज्ञानम्। इत्युक्ते प्रारम्भिकसमये सः किञ्चिदेव जानाति, तदुपरान्त एव सम्पूर्णविषयं जानाति। प्रारम्भिकसमये विद्यार्थिनः भाषा अधिगमः भाषिकखण्डेभ्यः, लघु लघु भाषाखण्ड इत्युक्ते पिता इति वक्तुं न पारयति, पा इति वदति, वक्तुं शिक्षकः तु भिन्नविषयः अस्ति एव। तथैव लघु लघु शब्दखण्डातः आरम्भः भवति, वर्णानाम् उच्चारणम् आरम्भं करोति, अनन्तरम् अक्षराणां विषये ज्ञानं प्राप्तिः भवति एव। परवर्ती प्रश्नं पश्यामः, षष्ठप्रश्नः। भाषा अध्ययनार्थम् अन्तिमपर्यायो भवति। भाषा अध्ययनाय 4 सोपानानि सन्ति। 4 सोपानेषु अन्तिमं सोपानम् अस्माकं किं भवति? भाषणं, लेखनं, वाचनं, श्रवणं। समुचितविकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। भाषा अध्यापनार्थम् अन्तिमप्रयत्नः भवति। समुचितविकल्पः अत्र भवति लेखनम् इति। भाषा अध्यापनार्थम् अत्र सम्यक् विकल्पः भवति वा सम्यक् उपायः अस्माकं प्रचलति, लेखनम् अन्तिमं भवति एव। यदि कश्चन लेखनी यदि सिद्धः भवति चेत् सम्पूर्ण भाषाज्ञाने भाषा तस्य अधिग्रहणम् अभवत्, अधिगमः अपि अभवत् इति वक्तुं पारयामः एव। परवर्ती प्रश्नः अस्ति, सप्तमप्रश्नः। भाषा अधिगमार्थं कण्ठस्थीकरणम् अङ्गरूपेण भाषाशिक्षकस्य कः उपागमः स्वीकरोति? भाषा अधिगमार्थं, भाषाम् अधिगमः इत्युक्ते अवगन्तुम् इति वक्तुं शक्नुमः एव। अधिगमः इति विषये तु अहं पूर्वमेव सूचितवान्। न जानन्ति चेत् तत्र ऐ बटन् मध्ये वीडियो अस्ति, गत्वा द्रष्टुम् अर्हन्ति एव। भाषा अधिगमनिमित्तं कण्ठस्थीकरणम् अङ्गरूपेण भाषाशिक्षणस्य कः उपागमः स्वीकरोति? भाषा अवगन्तुं कण्ठस्थीकरणः, संरचनात्मक उपागमः अप्रोच, व्याकरण अनुवाद पद्धति ग्रामर एंड ट्रांसलेशन मेथड, संप्रेषणात्मक उपागमः कम्युनिकेटिव अप्रोच, संपूर्ण शारीरिक प्रतिक्रिया टोटल फिजिकल रेस्पॉन्स। समुचितं विकल्पं ये जानन्ति वक्तुमर्हन्ति एव। अत्र पश्यामः चेत् अत्र समुचितविकल्पः भवति द्वितीयविकल्पः एव, व्याकरण अनुवाद पद्धति। भाषां यथा पश्यतु, इदानीम् अहं संस्कृतं पाठयामि, अत्र संस्कृतविषयं पाठयामि, अतः अहं किं करोमि, अत्र अधिकाधिकः संस्कृतभाषा एव वदामि। यदि ट्रान्स्लेशन् कृत्वा वदामि चेत् भवतः अवगमनम् अधिकाधिकं भवति। एकवारं वदन्तु एव का भाषा भवतां कृते अत्यन्तं सरलं भवति। अत्र बोधनकाले मातृभाषा ओडिया अथवा संस्कृतभाषा। भाषा अधिगमनिमित्तं कण्ठस्थीकरणस्य अङ्गरूपेण इत्युक्ते भाषां यदि भवन्तः अवगमनं भविष्यति कया भाषा भवति, अथवा कण्ठस्थीकरणनिमित्तम् अङ्गरूपेण एकम् अङ्गरूपे कः स्वीकरोति,
समुचितविकल्प व्याकरण अनुवादपद्धतिः। इतोपि एकम् उदाहरणम् अत्र वदामि, पश्यन्तु। भवतां विषय अवगमनम् अभवत् एव। रघुवंश इति अस्ति, तत्र प्रथमं प्रारम्भिकश्लोकम् अस्ति, तस्य अवबोधनम् एव अभवत् एव। भागार्थ सम्प्रत्यय एवं प्रकारेण अस्ति, तत् सम्पूर्णं रूपेण भवतां मुखतम् अभवत्। किन्तु तस्य व्याख्यानम् अथवा भावार्थं लेखनाय यदा शिक्षकः वदति, तदा भवन्तः किं कुर्वन्ति, किञ्चित् समस्याम् अनुभवन्ति। तदर्थं भवन्तः किं कुर्वन्ति, सम्पूर्णश्लोकस्य कण्ठस्थीकरणं कुर्वन्ति। तस्य भावार्थः अथवा व्याख्या टीका इत्यादि यत्र कुत्रापि उल्लिखितः अस्ति तदपि भवन्तः पठन्ति। अनेन किं भवति, एतत् कण्ठस्थीकरणम् एव भवति। अतः भाषा अधिगमार्थं कण्ठस्थीकरणस्य अङ्गरूपेण भवति व्याकरण अनुवादपद्धतिः एव। परवर्ती प्रश्नं पश्यन्तु। अध्यापकस्य घनिष्ठं मित्रम् अस्ति, शिक्षकस्य घनिष्ठं मित्रम् अत्र भवति इति प्रश्नं करोति। छात्रः सुधाखण्ड, पत्नी श्यामपट्टः। अत्र वक्तुं पारयामः एव, छात्रस्य अथवा शिक्षकस्य घनिष्ठं मित्रं श्यामपट्टः एव भवति। यतोहि श्यामपट्टेन विना शिक्षकः किमपि कर्तुं न शक्नोति। इदानीन्तनयुगे यदि शिक्षकः किमपि वदति चेत् तत्र यूट्यूब् अथवा डिजिटल् प्लाट्फार्म् मध्ये भिन्नं भिन्नं भवति, किन्तु शिक्षकस्य यदि घनिष्ठं मित्रं यदि कश्चन भवति तर्हि सः वर्तते श्यामपट्टः एव। परवर्ती प्रश्नं प्रति गच्छामः। नवमः प्रश्नः अस्ति। काव्या एका भाषाशिक्षिका अस्ति। सा विषय अनुगुणं शब्दानाम् आहरणं कर्तुं तेषां सहगामी शब्दानां च आहरणं कर्तुं छात्रा निर्दिशति। एषा योजनापद्धतिः ज्ञायते। विन्यासः इति, शब्दजालः इति, शब्दक्रीडा इति, शब्दनिर्माण इति। एषः प्रश्नः 2021 CHT मध्ये आसीत् एव, संस्कृतविषये एव। एतस्य समुचितं पुनरपि एषः प्रश्नः सीटेट् 2019 जुलै मध्ये अपि आसीत् एव। समानप्रश्नः आसीत् एव। अतः प्रश्नस्य समुचितम् उत्तरं किमस्ति ततः भवन्तः द्रष्टुम् अर्हन्ति। सीटेट् आन्सर् कीतः। काव्ये एका भाषाशिक्षिका अस्ति। पेपर् 1 मध्ये सीटेट् इत्यत्र अस्ति। काव्ये एका किम् अस्ति, भाषाशिक्षिका अस्ति। सा किं करोति, विषय अनुगुणं शब्दानाम् आहरणं कर्तुम्। इदानीं पश्यन्तु, सः लङ्लकारविषये पाठयति। तत्र 8मी कक्षायाः पुस्तके अस्ति एव जीवनस्य रहस्यं। तत्र लङ्लकारस्य पाठनविषये अधिकं ध्यानं ददाति। लङ्लकारसम्बन्धीय शब्दानाम् आहरणार्थं सः किं करोति, सहगामी शब्दानाम् इत्युक्ते तस्य पर्यायवाचि शब्दानाम् एव किञ्चित् विषये ज्ञानं ददाति, निर्दिशति, पुनश्च निर्देशमपि ददाति। एषा योजना कुत्र चलति अथवा एषा योजना कुत्र सम्यक् भवति इति प्रश्नं करोति। 4 विकल्पः विन्यास इति, तदुपरान्त शब्दजालः इति, शब्दक्रीडा इति, शब्दनिर्माण इति। समुचितं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। एतस्य उत्तरमपि CHT मध्ये अपि भिन्नं भवान् किमर्थं वदति इति केचन वदन्ति। CHT आन्सर् की मध्ये यद् आसीत् विगतवर्षस्य तद् प्रोविजनल् आसीत्, न तु तद् सत्यासत्यम् आसीत्। अतः वक्तुं पारयामः, अत्र समुचितविकल्पः अस्ति प्रथमः विकल्पः विन्यासः इति। सहगामी शब्दानां विषय अनुगुणं शब्दानाम् आहरणं कर्तुं, सहगामी शब्दानां च आहरणं कर्तुं छात्रा निर्दिशति। एषा योजना अथवा पद्धति वक्तुं पारयामः, तदेव इति विन्यासः इति। परवर्ती प्रश्नः अस्ति। श्यामफलस्य अधिक उपयोगं निमित्तं परामर्शः कस्मिन् सिद्धान्ते अस्ति। श्यामपट्टस्य अधिकाधिकप्रयोगार्थं कस्मिन् सिद्धान्ते एव प्रयोगम् एव वदति। अभ्याससिद्धान्ते, सक्रियतायाः सिद्धान्ते, रुचेः सिद्धान्ते, मौखिककार्यस्य सिद्धान्ते। पश्यन्तु, मौखिककार्यार्थं कदापि श्यामपट्टस्य प्रयोगः न भविष्यति, अभ्यासार्थम् अपि न भविष्यति। तर्हि कुत्र भवति नाम रुचेः सिद्धान्तः। छात्राणां विषयपठने रुचिः कदा समागमिष्यति, यदा वयं श्यामपट्टे किमपि कुर्मः इति। इत्युक्ते काठिन्यनिवारणार्थं यदि वयं मौखिकं कुर्मः चेत् समस्या, कष्टम् अशुद्धिसंशोधनार्थं श्यामपट्टस्य प्रयोगः भवतु। विषय अवबोधनिमित्तमपि बिन्दून् अपि तत्र लिखितुम् अर्हति। अतः श्यामफलस्य अधिकाधिक उपयोगनिमित्तं रुचेः सिद्धान्ते एव नियमः उल्लिखितः अस्ति। परवर्ती प्रश्नः अस्ति। छात्राणां भाषादक्षता परीक्षणं कर्तुं शिक्षिका तद् रिक्तस्थानं पूरयितुं छात्रान् निर्दिशति। एकं प्रश्नपत्रं प्रस्तौति, तस्मिन् सा प्रत्येकं पञ्चमं पदं प्रत्याहृत्य एकं परिच्छेदं ददाति। छात्रं पञ्चमम् एवं प्रकारकः परीक्षाविधिः ज्ञायते। नाम किं करोति, अत्र एका शिक्षिका छात्राणां भाषादक्षता कियत् अस्ति तदर्थं शून्यस्थानं पूरणम् इति। अत्र किं नाम रिक्तस्थानं पूरयति इति शून्यस्थानपूरणार्थम् एका व्यवस्था करोति, किन्तु तत्र एकः अनुच्छेदः अस्ति। प्रदर्शयामि अत्र कथं भवति एतादृशी व्यवस्था।
अत्र एकः अनुच्छेदः अस्ति। अनुच्छेदे शिक्षकः किं करोति नाम प्रत्येकस्य प्रथमम् अथवा द्वितीयं पदम् एकमेकं पदं स त्यजति। इदानीं सः छात्रान् एतत् पूरयितुम् एव वदति। तस्मिन् समये यदि एषा पद्धतिः चलति तर्हि तादृशी पद्धतिः का पद्धतिः भवति इति सः पृच्छति एव। समुचितम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अवबोधपूर्वकं पठनमिति रीडिंग कंप्रेशन शब्दज्ञान परीक्षा वोकाबुलरी टेस्टिंग करोति। पुनश्च शून्यस्थानं पूरणं फिलिंग दी ब्लैंक्स इति भवति अथवा क्लोज परीक्षा इति। अत्र समीचीनविकल्पः भवति क्लोज परीक्षा इति भवति। एतादृशी परीक्षा क्लोज परीक्षा इति उच्यते एव। कदाचित् छात्राः जनाः अपि वदन्ति एषा परीक्षा फिलिंग द ब्लैंक्स इति, किन्तु एतत् किम् अस्ति सः विषये तस्य कियत् ज्ञानम् अस्ति तस्य ज्ञानार्थमेव एतादृशी व्यवस्थां करोति एव। अनन्तरम् अत्र प्रथमप्रश्नः अस्ति एव। पूर्वभिडिये प्रथमविकल्पं कदाचित् अहम् उक्तवान् आसम्। प्रश्नं पश्यन्तु, मातृभाषा आधारितः बहुभाषावाद नाम किम्? मातृभाषा आधारित बहुभाषावाद नाम किं? केवलं मातृभाषायाः अधिगमः, मातृभाषा माध्यमेन अधिगमः, प्रथम मातृभाषायाः अधिगमः तदनन्तरम् अधिकानां भाषाणां योगः। परवर्ती समये अस्ति अनेकभाषाणां विदेशीभाषाणां मातृभाषारूपेण अध्ययनम्। अत्र मित्राणि समुचितविकल्पः अत्र भवति, तृतीयविकल्पः एव भवति। अहं तदा एव चतुर्थ इति उक्तवान् आसं भ्रमवशात्। कदाचित् प्रारम्भिकसमये प्रथमं मातृभाषा अधिगमः, प्रारम्भिकसमये मातृभाषां बोधयति, तदनन्तरम् अन्यभाषाणाम् एव प्रयोगं सः कारयति। तदेव भवति मातृभाषा आधारितः बहुभाषावादः इति। मातृभाषा तत्र आधारः भवति। कदाचित् तत्र पाठनाय अपि अन्यभाषां पाठयति। यदि उत्कले यदि सः पाठयति, उत्कले मातृभाषा भवति ओडियाभाषां पाठनीयं, नाम इदानीं संस्कृतं पाठनीयं षष्ठीकक्षाछात्राणां कृते अथवा अष्टमीकक्षाछात्राणां कृते, इतोपि एका भाषा भवति, तस्मिन् स्थाने मातृभाषाप्रयोगं कर्तुं शक्नुमः एव। तदेव उच्यते मातृभाषा आधारितः बहुभाषावादः इति। परवर्ती प्रश्नः अस्ति 12 प्रश्नः। वाग्रूपं भावप्रकटनम् इत्युक्ते किम्? वाग्रूपं भावप्रकटनम् इत्युक्ते किम्? भाषणं, लेखनं, पठनं, श्रवणं। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। वाग्रूपं भावप्रकटनम् इत्युक्ते किम्? मित्राणि अत्र समीचीनम् उत्तरं किम् अस्ति भवन्तः वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं भवति भाषणम् इति। भाषणमेव भवति, वाक्रूपेण वदामः तदपि भावप्रकटनं भवति, संशयः नास्ति एव। लिखितरूपेण भावप्रकटनम् इत्युक्ते लेखनम् इति उच्यते, किन्तु वाक्रूपेण भावप्रकटनम् एव भाषणम् इति उच्यते। परवर्ती प्रश्नः अस्ति 13 प्रश्नः। सम्भाषणसमये उचितेन उच्चारणेन सह समुचितशब्दानां समुचितक्रमेण प्रयोगः। यदा सम्भाषणं वयं कुर्मः तस्मिन् समये उचितेन उच्चारणेन सह, अर्थात् प्रत्येकशब्दः अस्ति चेत्, वर्णः अस्ति चेत् वर्णस्य सम्यक् रूपेण उच्चारणं कथं भवति, तेन सह समुचितशब्दानां समुचितक्रमेण प्रयोगः, प्रत्येकस्य शब्दस्य समुचितक्रमेण प्रयोगः। एतादृशी प्रक्रिया कीदृशी प्रक्रिया भवति? सम्यक् उत्तरम् अत्र भवति सम्भाषणप्रक्रिया। इत्युक्ते सम्भाषणसम्पर्के अस्ति, अतः सम्भाषणं भवति, अत्र संशयः नास्ति। परवर्ती प्रश्नं पश्यन्तु। संस्कृते मौखिकपरीक्षायाः कस्य कौशलस्य मूल्याङ्कनं कर्तुं शक्नुमः? मौखिकरूपेण कस्य परीक्षायाः मूल्याङ्कनं कर्तुं पारयामः? श्रवणस्य, पठनस्य, भाषणस्य, लेखनस्य। मौखिकसम्बन्धी परीक्षा अस्ति, अतः अत्र सम्यक् उत्तरं भवति भाषणस्य इति। यतोहि परीक्षा द्विविधम् अस्ति, मौखिकं, लिखितं। यदि वयं किमपि वदामः तस्यापि अहमेकां कथां श्रावयामि छात्राणां कृते, अनन्तरं प्रश्नान् पृच्छामि, छात्राः लिखित्वा दर्शयिष्यन्ति, अन्यथा मौखिकरूपेण प्रदर्शयिष्यन्ति। यदि मौखिकरूपेण प्रदर्शयन्ति तदेव भवति भाषणमेव। सम्यक् उत्तरम् अत्र भवति सम्यक् विकल्पः भाषणमिति उच्यते एव। परवर्ती प्रश्नं पश्यन्तु। कथाकथनम् एकं शिक्षणशास्त्रीयम् उपकरणम् अस्ति, तस्य उपयोगः क्रियते। कथाकथनम् इत्युक्ते शिक्षकः कथां वदति, पुनश्च छात्राः अपि तामेव कथां श्रावयन्ति। एतादृशी कथाकथनं प्रक्रिया शिक्षणीयशास्त्रे अपि एकम् उपकरणरूपेण व्यवहारं भवति। तस्य उपयोगः कुत्र भवति इति प्रश्नं करोति सः। श्रवणगतिविधिः छात्रान् नियोजयितुं, छात्राणां सम्भाषणकौशलस्य विकासार्थं, भाषासाहित्यकौशलस्य विकासार्थं, कक्षायाम् अनुशासनं पालयितुं। पश्यन्तु अत्र समीचीनम् उत्तरं किं भवति? प्रत्येकविकल्पविषये अपि सामान्यरूपेण स्पष्टतां करोमि।
कक्षायाम् अनुशासनं पालयितुम् अनुशासनपालनार्थम् इतोपि विधयः सन्ति। कथाकथनं कारयामः चेत् विशृङ्खलाय भवति, अतः अयं विधि न सम्यक् एव। प्रथमविकल्पं पश्यन्तु, श्रवणगतिविधि छात्रान् नियोजयितुं। श्रवणकार्यार्थं छात्रान् नियोजयामः वा न, छात्रापि वदन्ति चेत् तत्र उभयकार्यं चलति, उभयकेन्द्रितशिक्षा भवति। केवलं श्रवणं चलति चेत् शिक्षककेन्द्रितं भवति। छात्राणां सम्भाषणकौशलस्य विकासार्थं अयं विकल्पः कदाचित् सम्भवितुम् अर्हति एव। छात्राणां सम्भाषणकौशलस्य विकासार्थं वयं कथाकथनकार्यं चालयितुं शक्नुमः, किन्तु छात्राणां विकासात् अधिकम् अत्र उपकरणरूपेण अस्ति, अतः अयमपि न भवति। भाषासाहित्यकौशलस्य विकासार्थं पश्यामः चेत् अत्र सम्यक् उत्तरं भवति भाषासाहित्यकौशलस्य विकासार्थम्। अहमेकां कथां श्रावितवान्, इदानीं छात्रान् अहं वदामि, भवन्तः एकां कथां श्रावयतु। अनन्तरं छात्रापि अन्यमेकां कथां श्रावयन्ति। एतादृशी प्रक्रिया प्रचलति इत्युक्ते साहित्यस्य विकासं भवति। अतः सम्यक् विकल्पः एतदेव वर्तते। तृतीयः, अद्यतनशिक्षायाः प्रमुख उद्देश्यं किं? व्यक्तित्वविकासः, सामाजिकसम्प्रेषणं, सामाजिकनागरिकतायाः विकासः, दण्डदानम् इति। समीचीनम् उत्तरं ये जानन् वक्तुम् अर्हन्ति एव। अद्यतनशिक्षायाः प्रमुख उद्देश्यं किम् अस्ति इति। अत्र सम्यक् विकल्पः भवति सामाजिक इत्युक्ते नागरिकायाः विकासः। व्यक्तित्वविकासः नाम आवश्यकमस्ति, अत्रापि संशयः नास्ति एव। पुनश्च सामाजिकसम्प्रेषणमपि आवश्यकं, किन्तु सर्वाधिक आवश्यकं किं? सामाजिकनागरिकतायाः विकासः एव। परवर्ती प्रश्न 17 ससन्दर्भव्याकरणम् इत्युक्ते लाङ्ग्वेज् काण्टेक्स्ट् नाम किं? पुनः पुनः अभ्यासबलेन व्याकरणस्य अधिगमनं, वारं अभ्यास यद् वदामः तद्वा, पूर्वरूपाणां ज्ञानम् अनन्तरं प्रयोगं प्रति प्रवृत्ति। प्रारम्भिकसमये रूपाणाम् अध्ययनं कारयति, यदा अस्माकं निगमनपद्धतिः अथवा अवरोहपद्धत्यां चलति। प्रारम्भिकसमये रूप इत्युक्ते नियमं श्रावयति, अनन्तरं तस्य प्रयोगविषये वदति। अथवा स्वाभाविकभाषया उदाहरणेषु रूपाणां परिचयः तथा सन्दर्भे तेषाम् अध्ययनं, व्यवस्थितसंरचना माध्यमेन रूपाणाम् अधिगमनं, येन विद्यार्थी क्रमशः विकासः प्राप्नोति। समीचीनम् उत्तरम् अत्र किं भवति भवन्तः वक्तुम् अर्हन्ति एव। अत्र सम्यक् विकल्पः भवति स्वाभाविकभाषायाः उदाहरणेषु रूपाणां परिचयः। प्रारम्भिकसमये उदाहरणानि, तदनन्तरमेव तेषां सन्दर्भे अध्ययनं प्रचलति एव। अतः सम्यक् विकल्पः अत्र भवति तृतीयविकल्पः। प्रारम्भिकसमये उदाहरणं, तदुपरान्त एव नियमनिर्धारणम् इति। एतदेव सम्यक् उत्तरम् अत्र भवति, तृतीयविकल्पः। परवर्ती प्रश्नं प्रति गच्छामः। व्याकरणं पाठनाय समुचितपद्धतिः भवति एव, नाम आरोहपद्धतिः। प्रारम्भिकसमये उदाहरणानि प्रस्तौति, अनन्तरमेव तत्र नियमं प्रति गच्छति। परवर्ती प्रश्नं गच्छामः। छात्राः श्रवणापेक्षया पठनेन अधिकं ज्ञानं समुपार्जयन्ति इति परामर्शः विद्यते। छात्राः श्रवणापेक्षया पठनेन अधिकं ज्ञानं प्राप्नुवन्ति, एतत् स्मरणे स्थापयन्तु। पठनापेक्षया लिखनेन तदेव स्मृतिमध्ये अधिक चिरकालं तिष्ठति, एतदपि सिद्धान्तः वर्तते लेखनकौशलस्य। किन्तु अत्र प्रश्नमस्ति श्रवणापेक्षया पठनेन अधिकं ज्ञानं समुपार्जयन्ति इति परामर्शः विद्यते। एतादृशपरामर्शः कुत्र अस्ति इति पृच्छति एव। सम्यक् विकल्पः अत्र भवति पठनकौशले एव। पठनकौशले एव एषः नियमः अस्ति यत् श्रवणापेक्षया अधिकं पठन्ति चेत् ज्ञानवर्धनं भविष्यति इति। अधोलिखितेषु कस्य कौशलस्य विकासार्थम् इत्यस्मिन् ग्रहणं न भवेत्? व्याख्यानसमये टिप्पणीसङ्कलनं, पठनसमये टिप्पणीलेखनं, सारांशलेखनं, कस्यचित् कार्यक्रमस्य कृते योजनापत्रलेखनम्। इत्युक्ते कुत्र टिप्पणीलेखनस्य आवश्यकता अस्ति, कुत्र लेखनकौशलस्य विकासार्थम् आवश्यकता नास्ति। एतदपि प्रश्नः अपि आसीत् एव CST 2021 मध्ये। CST 2021 मध्ये संस्कृते एव प्रश्नः आसीत् एव। समानप्रश्नः अपि CTET मध्ये अपि आसीत् एव। कुत्र लेखनस्य आवश्यकता न भवति एव। व्याख्यानसमये टिप्पणी तु निश्चितरूपेण आवश्यकं। यदि कश्चन व्याख्यानं ददाति अथवा कश्चन पठित्वा स्थापयति चेत् सः तत्र टिप्पणीं लिखति एव। पठनसमये अपि टिप्पणीं करणीयं, तदपि आवश्यकं भवति। पुनश्च सारांशलेखनं, विषयस्य सारांशलेखनार्थमपि टिप्पणी आवश्यकं। कस्यचित् कार्यक्रमस्य कृते योजनापत्रलेखनं, तस्मिन् समये लेखनं तावत् न आवश्यकं भवति। अतः सम्यक् विकल्पः अत्र चतुर्थः एव भवति। परवर्ती प्रश्नं गच्छामः। आकाशवाणी इति किं प्रकारकं साधनम् अस्ति? दृश्यसाधनं, श्रव्यसाधनं, श्रव्यदृश्यसाधनं, क्रियासाधनं। मित्राणि पश्यामः चेत् अत्र समुचितविकल्पः भवति
आकाशवाणी अस्माकं श्रव्यसाधनं भवति। उपकरणानि त्रिषु भागेषु विभक्तः श्रव्यसाधनं, दृश्यसाधनं, श्रव्यदृश्यसाधनम्। आकाशवाणी अस्माकं श्रव्यसाधनं भवति। परवर्ती प्रश्नं पश्यन्तु। पाठ्यपुस्तकनिर्मातारः वृत्तपत्रं पत्रिकादि मूललेखेभ्यः पाठान् कविताः वर्णनानि समाहृत्य पाठ्यपुस्तकेषु नियोजयन्ति। किमर्थम्? यदि भवन्तः पुस्तकानि पश्यन्ति चेत् पुस्तकेषु किं भवति नाम ये खलु निर्मातारः भवन्ति ते किं कुर्वन्ति वृत्तपत्रम् इत्युक्ते मेगाजिन् तः भवतु अथवा विशिष्टलेखकानां कृतितः भवतु अथवा न्यूस् पेपर् तः भवतु एवम् एवं विषयान् सङ्गृह्य स्थापयन्ति। किमर्थं स्थापयन्ति? तेषु विश्वसनीया स्वाभाविकी च भाषा विद्यते, नाम तत्र उत्तमभाषा अस्ति, विषयः अपि स्पष्टं तत्र भवति। पाठ्यपुस्तकनिर्मातृभ्यः यानि तानि रोचन्ते एतत्तु कदापि न भवति एव। अभ्यासप्रश्नानां निर्माणे तेषाम् उपयोगिता भवति, एतदपि न भवति, यतो विषयनिर्धारणं न भवति, अतः अभ्यासे अपि तत्र अधिकं ध्यानं न भवेत्। तानि पठनार्थम् उपयोगिनी भवन्ति, एतदपि असम्यक् अस्ति, अतः सम्यक् भवति एव प्रथम एव। तेषु विश्वसनीयस्वाभाविकी च भाषा वर्तते एव। परवर्ती प्रश्नं प्रति गच्छामः। पाठ्यपुस्तके निर्माणे आन्तरिकपक्षस्य सिद्धान्तः भवति रोचकता, सौद्देश्यता, व्यावहारिकता, पूर्वोक्ता त्रयम् इति। पाठ्यपुस्तकनिर्माणे किमर्थम् एव आन्तरिकः भवति? सम्यक् उत्तरम् अत्र पूर्वोक्तत्रयः अस्ति इति। परवर्ती प्रश्नं पश्यन्तु। शिक्षकः एकं पाठं स्वगत्या पठति, विद्यार्थिनः समूहेषु विभज्य मुख्यबिन्दून् समादृत्य पाठस्य पुनः निर्माणं कुर्वन्ति। एवं विधं कार्यम् अस्ति श्रुतलेखः, व्याकरणश्रुतलेखः, कार्यस्य पुनर्लेखनं, पारस्परिकश्रुतलेखः इति। मित्राणि अत्र समुचितविकल्पः अहमत्र वदामि, द्वितीयविकल्पः एव। यतो शिक्षकः प्रारम्भिकसमये विषयस्य अवबोधनं कारयति, तदनन्तरं छात्राः स्वेच्छया लिखन्ति। अनेन छात्राणां व्याकरणे कियत् शुद्धता अस्ति तद् वयं ज्ञातुं पारयामः, छात्राः कियत् श्रुतवन्तः तदपि वयं ज्ञातुं पारयामः। अतः सम्यक् विकल्पः एव द्वितीयविकल्पः एव भवति। ग्रामर् डिक्टिशन् अथवा व्याकरणश्रुतलेखः इति एव उच्यते एव तथैव। परवर्ती प्रश्नं प्रति गच्छामः। रिक्तस्थानं पूरणं, सत्यसत्यनिर्णयः, बहुसमाधानप्रश्नः च इत्येते प्रकाराः कस्याः परीक्षायाः सन्ति? शलाकापरीक्षायाः, वस्तुनिष्ठपरीक्षायाः, निबन्धपरीक्षायाः, अन्ताक्षरीपरीक्षायाः। कस्यां परीक्षायां रिक्तस्थानपूरणं भवति, ट्रू एंड फॉल्स भवति, पुनश्च बहुविकल्पात्मकप्रश्नः भवति। एतादृशप्रश्नाः यत्र भवन्ति सा परीक्षा का भवति? सम्यक् विकल्पः अत्र भवति वस्तुनिष्ठपरीक्षायाम् एव एतादृशप्रश्नाः समागच्छन्ति। प्रथमः भाषा विकासः साधारणतया ज्ञायते। प्रारम्भिकसमये भाषा विकासः यदि भवति चेत् तत् किं ज्ञायते? अधिगमः अभवत् इति, अधिग्रहणम् अभवत् इति, परिवर्धनम् अभवत् इति, संज्ञानम् अभवत् इति। मित्राणि अत्र समुचितविकल्पः भवति अधिग्रहणम् अभवत् इति। नाम प्रारम्भिकसमये भाषा विकासः भवति चेत् तद् छात्रस्य अधिग्रहणम् अभवत् इति उच्यते एव। परवर्ती प्रश्नं पश्यन्तु। शिक्षाक्षेत्रे उपचार इति शब्दस्य को अर्थः? शिक्षाक्षेत्रे उपचार इति शब्दस्य को अर्थः भवति? अधिगमनम्, अवबोधनं, सविधदोषाणां निराकरणं, सम्प्रेषणम्। उपचार इत्युक्ते तस्य अर्थं किं भवति? अत्र समुचितविकल्पः भवति सर्वविधदोषाणाम् एव निराकरणम्। इत्युक्ते भवन्तः अवगच्छन्ति इति प्रायतः चिन्तयामि। उपचार इत्युक्ते किं भवति? ट्रीट्मेण्ट् भवति। ट्रीट्मेण्ट् कदा कुर्मः? यदा दोषस्य निराकरणं भवति तदेव ट्रीट्मेण्ट् भवति। यतः सम्यक् विकल्पः अत्र सर्वदोषाणां निराकरणम् एव उपचारः इति उच्यते एव। कस्यचित् शिक्षिकायाः कक्षायां छात्राणां मातृभाषा विभिन्नाः सन्ति। सा प्रत्येकं छात्रं स्वस्वभाषया परस्परम् अभिवादयितुं निर्दिशति। प्रतिदिनं छात्राः विभिन्नभाषाणां शब्दैः परिचयार्थं प्रयत्नशीलाः भवन्ति। एवं शिक्षिका साधनरूपेण अधोलिखितेषु कथमम् आश्रयति? संसाधनरूपेण बहुभाषावादः, बहुभाषिकता, योजनारूपेण विभिन्नता, पुनश्च भाषैकवादः इति, भाषिकवाद इति। अत्र यदि पश्यामः चेत् सामान्यरूपेण प्रश्नस्य अवगमनं कारयामि। यथा केन्द्रीयविद्यालयेषु एषा समस्या दृश्यते प्रायतः। विभिन्नभाषाभाषी छात्राः तत्र पठन्ति। तत्र शिक्षिका समागत्य सर्वेषां कृते समानभाषाः ज्ञातव्याः। इत्युक्ते कश्चन ओडियाभाषी अस्ति चेत् तस्य तेलुगु किञ्चित् ज्ञातव्यं, तेलुगुभाषी छात्रः अस्ति चेत् तस्य कृते किञ्चित् ओडियाभाषा अपि ज्ञातव्यम्। एवं प्रकारेण सः चिन्तयति एव। एवं विचिन्त्य सः किं करोति? नाम प्रारम्भिकसमये एव तेषां समस्याः समाधानार्थं कक्षां प्रति समागमनात् पूर्वं वदति स्वस्वमातृभाषया भवन्तः वार्तालापं कुर्वन्तु। अनया पद्धत्या वा अनया उपकरणम्, एतद् उपकरणं किम् इति उच्यते?
अत्र सम्यक् उत्तरं भवति संसाधनरूपेण बहुभाषावादः इति। एतदेकं साधनं भवति, बह्व्यः भाषा अपि ज्ञानमपि भवति। सम्यक् उत्तरं प्रथमविकल्पे भवति। शैक्षिक अनुसन्धान प्रशिक्षण परिषद कतमे वर्षे आन्तरिकमूल्याङ्कनस्य उपरि बलम् अददात्? 1965 तमे वर्षे, 1947 तमे वर्षे, पुनश्च 1975 तमे वर्षे, 67 तमे वर्षे। सम्यक् उत्तरम् अत्र भवति 1975 तमे वर्षे एव शैक्षिक अनुसन्धान प्रशिक्षण परिषद आन्तरिकमूल्याङ्कनार्थम् अधिकं बलम् अददात् एव। परवर्ती प्रश्नः अस्ति, विद्यार्थिभ्यः एकस्याः भाषायाः परिचयार्थं कथमः मार्गः न समुचितः? भाषा परिचयनिमित्तं कश्चन मार्गः, कः मार्गः उत्तमः नास्ति इति पृच्छति एव। अन्त्य अनुप्रास कविताभिः गीतैः च शब्दलघुवाक्यैः च वर्णमालायाः अक्षराणां शिक्षणेन मौखिक श्राविक आदानप्रदानद्वारा। अत्र सम्यक् विकल्पं यदि पश्यामः तदा पूर्वं किञ्चित् विकल्पानां विषये स्पष्टतां करोमि। अन्ते अनुप्रासिक कविताभिः, कविताद्वारा भाषाशिक्षणं भाषाधिगमः सामान्यरूपेण सम्यक् भवति। एकं कवितां शिक्षकः श्रावयति, छात्राः कवितां श्रोतुम् इच्छन्ति, अतः एषा प्रक्रिया सम्यक् अस्ति। श्रवणप्रक्रिया प्रचलति एव अत्र। यथा तदर्थमेव प्रारम्भिकशिशूनां कृते आङ्ग्लशिक्षिका पाठयति ट्विङ्कल् ट्विङ्कल् लिटिल् स्टार्, अतः अयं मार्गः समुचितः अस्ति। शब्दः लघुवाक्यै च श्रवणकौशलस्य विकासं भवति, कौशलसन्दर्भात् एव प्रश्नः अस्ति। श्रवणकौशलस्य विकासं भवति, अतः शब्दः लघुवाक्यै च अपि शिक्षार्थीनां कृते ज्ञानप्रदानमपि भवति एव। वर्णमालायाः अक्षराणां शिक्षणेन, वर्णमाला अक्षराणां यदि प्रारम्भिकसमये एव ज्ञानप्रदानं कुर्मः चेत् तत्र शिक्षादानम् अस्माकं सफलं न भवति। मौखिकश्राविकप्रदानद्वारा एतदपि किं भवति, श्रवणकार्यस्य विकासं करोति, अतः एतत्त्रयं श्रवणकौशलस्य विकासार्थं प्रयत्नशीलाः भवन्ति। किन्तु तृतीयविकल्पः वर्णमाला पुनश्च अक्षराणां यदि शिक्षणं तेषां कृते प्रारम्भिकसमये दद्मः चेत् तेषां भाषाविकासः कदापि न सम्भवति। अतः अत्र समुचितविकल्पं यदि पश्यामः चेत् तृतीयविकल्पः, यतोहि प्रारम्भिकसमये बालानां कृते वर्णमाला अथवा अक्षराणां ज्ञानं न दातव्यम्। परवर्ती प्रश्नं पश्यन्तु। प्रस्तावना प्रश्नानां मूल्य आधारो वर्तते। विषयप्रवेशः, समस्याप्रश्नः, पूर्वज्ञानप्राप्ति किमपि न। प्रस्तावनायां भवन्तः जानन्ति प्रस्तावना कथं भवति। यथा किमस्ति, श्रीक्षेत्रपुरी नगरी विषये प्रश्नः अस्ति, जगन्नाथधाम विषये प्रश्नः अस्ति। तत्र शिक्षकः जगन्नाथधाम इति पाठनात् पूर्वस्मिन् विषये सामान्यरूपेण चर्चां करोति। यथा प्रारम्भिकसमये सः वदति ओडिशा कस्मिन् देशे अस्ति, अनन्तरं छात्रः वदति ओडिशा भारतदेशे अस्ति। भारतस्य प्रसिद्धदेवः के सन्ति, अनन्तरं छात्रः वदन्ति हनुमान्, गणेशः, जगन्नाथः इति आगच्छति। जगन्नाथस्य प्रसिद्धधाम कः, छात्रः वदन्ति पुरी इति। अनन्तरम् अद्य वयं पुरी विषये पठामः, अथवा पुरीस्थ जगन्नाथस्य महिमा विषये पठामः। एवं प्रकारेण प्रक्रिया चलति। प्रस्तावना प्रश्नानां मूल्य आधारः कः भवति? सम्यक् विकल्पः भवति पूर्वज्ञानप्राप्ति। प्रस्तावनां किमर्थं वयं कुर्मः इत्युक्ते पूर्वविषयेन सह सामान्यरूपेण नूतनज्ञानं प्राप्स्यति, तत् आधारित्य एव वयं प्रस्तावना प्रश्नानां कुर्मः एव। मित्राणि, एते एव नाम प्राक्टिस् सेट् 3 मध्ये प्रश्नाः आसन्, तेषामेव उत्तराणि समुचितविकल्पाः एव आसन्। आशा करोमि भवन्तः अपि सकुशलं सत्रे भागं गृहीतवन्तः इति। सत्रं सम्यक् आसीत्, तर्हि अन्ये साकमपि एतत् शेर् कर्तुम् अर्हन्ति। विरमामि मित्राणि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि। इत्येव वयं प्रस्तावना प्रश्नानां कुर्मः एव। मित्राणि, एते एव नाम प्राक्टिस् सेट् 3 मध्ये प्रश्नाः आसन्, तेषामेव उत्तराणि समुचितविकल्पाः एव आसन्। आशा करोमि भवन्तः अपि सकुशलं सत्रे भागं गृहीतवन्तः इति। सत्रं सम्यक् आसीत्, तर्हि अन्ये साकमपि एतत् शेर् कर्तुम् अर्हन्ति। विरमामि मित्राणि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि।